अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः अर्जुन उवाच ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे माम् नियोजयसि केशव ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे माम् नियोजयसि केशव श्री भगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयस्सनित्यसन्न्यासी यो न द्वेष्टि न कांक्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते ज्ञेयस्सनित्यसन्न्यासी यो न द्वेष्टि न कांक्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक्
उभयोर्विन्दते फलम् एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत् साङ्ख्यैः प्राप्यते स्थानम् यत् साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति यः पश्यति स पश्यति यत् साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते यत् साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म योगयुक्तो मुनिर्ब्रह्म नचिरेणाधिगच्छति नचिरेणाधिगच्छति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म नचिरेणाधिगच्छति योगयुक्तो मुनिर्ब्रह्म நச்சிரேனாதிகச்சதி அனைவருக்கும் வணக்கம். ஐப்பசி அமாவாசை 1ஆம் தேதி ஐப்பசி அமாவாசை தீபாவளி கழிச்சு அடுத்த நாள் அமாவாசை. இன்னைக்கு வந்து மஞ்சள் அலங்காரம் போட்டிருக்கேன் அம்மாவுக்கு மயான கரண்டி. உங்களுக்கு பாருங்க எப்படி இருக்குன்னு பிடிச்சிருந்தா உங்களுக்கு லைக் பண்ணுங்க. பார்க்குறீங்க எல்லாத்துக்கும் நன்றி.